बोले गंगा मैया की जय। गंगा मैया के प्रातःकालीन दर्शन सभी भक्तों के ऊपर गंगा मैया की सदैव कृपा बनी रहे। जय माँ गंगे, हर हर गंगे। आज का शुभ दिन मार्गशीर्ष मास कृष्ण पक्ष षष्ठी तिथि सोमवार। नमामि गंगे तव पाद पंकजम सुरासुरैवन्दितदेव्यरूपं भोक्तें च मोक्तें च ददासि नित्यं भावानुसारेण सदा नराणां। पतितपावनी माँ गंगादेव्ये नमः। नमस्काराञ्जलिं समर्पयामि, नमस्करोमि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। सर्वारिष्टसु शांतिर्भवतु।